सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। 14 वर्षात्मकं वनवासं समाप्य श्रीरामः अयोध्याम् आगतवान्। तत्र तस्य राज्याभिषेकमहोत्सवः सम्पन्नः। सिंहासने श्रीरामः सीता च उपविष्टवन्तौ। पार्श्वे लक्ष्मणोऽपि उपविष्टः। पार्श्वयोः भरतशत्रुघ्नौ सुगन्धद्रव्याणि गृहीत्वा स्थितवन्तौ। परितः छत्रचामरादीन् गृहीत्वा वानरवीराः स्थितवन्तः। तदा झटिति लक्ष्मणः किमपि भाषितवान्। सर्वेषां दृष्टिः तस्य उपरि अपतत्। सः किञ्चित् विहस्य जृम्भणं कृत्वा निद्रामग्नः जातः। हासः किमर्थमिति सर्वेषामपि कौतुकम् आश्चर्यं च। एकैकस्यापि एकैकरीत्या चिन्तनम्। अहं राजाशया अग्रजं रामं वनं प्रेषितवान् इति लक्ष्मणः हसितवान् स्यात् इति भरतः अचिन्तयत् खेदेन। अहम् अग्रजं वालिनं मारयित्वा राज्यं स्वीकृतवान् इति लक्ष्मणः हसितवान् स्यात् इति वानरराजः सुग्रीवः चिन्तितवान्। अहं महावीरोऽपि श्रीरामस्य चरणदासः अस्मि। तद् दृष्ट्वा लक्ष्मणेन हसितं भवेत् इति हनुमान् अचिन्तयत्। अग्रजं परित्यज्य रामपक्षं प्रति आगतवान् अहम्, अतः लक्ष्मणस्य हासः आगतः स्यात् इति विभीषणः चिन्तितवान्। अस्माकं मन्त्रोच्चारणे दोषः जातः स्यात् किम् इति चिन्तयन्तः सभासदः खिन्नाः। हनुमान् लक्ष्मणं प्रबोधयितुं प्रायतत। लक्ष्मणः पार्श्वं परिवर्त्य गाढं सुप्तवान्। सुग्रीवः, भरतः, शत्रुघ्नः च लक्ष्मणं जागरयितुं प्रयत्नं कृतवन्तः। लक्ष्मणः निद्रावस्थायाम् एव नेत्रे उन्मील्य मां निद्रां कर्तुं विमुञ्चत इति अवदत्। निद्रां कुरु, परन्तु आदौ अस्माकं प्रश्नस्य उत्तरं देहि। त्वं किमर्थं हसितवान् इति अपृच्छत् हनुमान्। लक्ष्मणः अर्धनिद्राव्यवस्थायामेव उत्तरं दत्तवान्। अग्रजः भ्रातृजाया च यदा वनवासाय निर्गतौ तदा अहमपि ताभ्यां सह प्रस्थितः। वने प्रतिदिनं तयोः सेवां करोमि स्म। रात्रौ तयोः निद्रां कृतवतोः अहं जागरूकतया रक्षणं करोमि स्म। एकदा निद्रादेवी मम समीपम् आगत्य लक्ष्मण निद्रां कुरु इति अवदत्। अहं तदा अम्बा मां क्षमस्व, वनवासे अग्रज भ्रातृजाययोः रक्षणभारः मम उत्तरदायित्वं। 14 वर्षपर्यन्तं मत्समीपं त्वं मा आगच्छ इति प्रार्थितवान्। अतः एतावन्ति दिनानि मत्तः दूरे एव आसीत् सा। इदानीं राज्याभिषेकावसरे एव सा मत्समीपम् आगत्य लक्ष्मण तव 14 वर्षावधि समाप्तः इति ज्ञापनं कृतवती। तां दृष्टवतः मम हासः आगतः। अम्ब आगच्छ इति हसन् अहम् उक्तवान् इति। एवं कथयन् एव लक्ष्मणः पुनः जृम्भणं कुर्वन् निद्रां गतः। श्रीरामः सर्वं श्रुत्वा अनुजस्य शिरः स्पृष्टवान्।